மாதிரி திருப்பிங்க. अपरः अंशः भवद्भिः इदम् अयं पृष्टः निषेधः पर्युदासः अनयोः भेदः कः स्वरूपञ्च स्वरूपञ्च निषेधः पर्युदासः अनयोः शास्त्रीयो भेदः वर्तते. अहम् एकम् उदाहरणं प्रदर्श्य अनन्तरं वक्ष्यामि. अवश्यम् अपेक्षितं वर्तते. पर्युदासः इति यत्र उच्यते तत् विधिवाक्यं भवति. ततः पूर्वम् इदं मया वक्तव्यं. विधिः निषेधः उभयोरपि तथा विरोधो वर्तते. अत्यन्तभेदः वर्तते. पञ्चधा अत्यन्तभिन्नत्वात् भेदो विधिनिषेधयो. फल बुद्धि प्रमेय अधिकारि बोधकभेदतः पञ्चधा अत्यन्तभिन्नत्वात् भेदो विधिनिषेधयो इति भट्टमते वर्तते. विवरणं करोमि वा? इदानीं फलं पश्यतु. विधिस्थले अनुष्ठानं फलं भवति, प्रवृत्तिः फलं. निषेधस्थले प्रवृत्ति अभावः फलं. तर्हि फलभेदो वर्तते. बुद्धिः नाम विधिवाक्यस्य श्रवणानन्तरं अनेन अहम् अस्मिन् प्रवर्तितोऽस्मि इति बुद्धिर्जायते. निषेधवाक्यश्रवणोत्तरम् अस्मादहं निवर्तितोऽस्मि इति बुद्धिर्जायते. बुद्धिभेदः वर्तते. इत्युक्ते शब्दात् जायमानः यः अवगमः तत्रापि भेदः अस्ति. फलबुद्धि प्रमेयं किम्? प्रमेयः कः इत्युक्ते विधिना तस्य इष्टसाधनत्वं नूतनम् अवगम्यते. पूर्वम् अज्ञातं तत् प्रमेयं नाम पूर्वम् अज्ञातं विधिवाक्यात् अपूर्वतया यद् ज्ञातं तत् यागः स्वर्गसाधनम् इति विधिनैव ज्ञातं, ततः प्राक् न ज्ञातम्. निषेधस्थले तु अनिष्टसाधनत्वं ज्ञायते. कलञ्जभक्षणम् अनिष्टसाधनम् इति पूर्वं न ज्ञातम्, एतद् वाक्यश्रवणात् परं ज्ञातं. तर्हि प्रमेयभेदः वर्तते. अधिकारिभेदो यः अप्रवृत्तः वर्तते सः विधिस्थले अधिकारी. अप्रवृत्तस्य प्रवर्तनं विधिना क्रियते. यः प्रवृत्तः तं निवर्तयति निषेधवाक्यं. तर्हि अधिकारिभेदः वर्तते. बोधकं केवलः लिङ् केवल इत्युक्ते नञ् विना, नञ् रहितः, नञ् असमभिव्याहृतः लिङ् विधिः भवति. नञ् समभिव्याहृतश्चेत् तदानीं निषेधो जायते. एवं पञ्चधा अत्यन्तभिन्नत्वात् भेदो विधिनिषेधयोः, उभयोरपि भेदः अस्ति. अत्र निषेधः पर्युदासः इति यदा उच्यते तदानीं पर्युदासः विधिर्भवति न तु निषेधः. तस्य उदाहरणद्वयं शास्त्रे प्रदर्शितं वर्तते. तस्य व्रतम् इति समावर्तनं यस्य कृतं तस्य केचन नियमाः वक्ष्यन्ते इति आरम्भः कृतः. परन्तु अग्रे वाक्यानि एवं सन्ति. नेक्षेतोऽद्यन्तमादित्यं नास्त्यन्तं कदाचन इत्यादि. नोपरक्तन्न वारिस्थं न न इत्येव वर्तते. उद्यन्तम् आदित्यं नेक्षेत. नेक्षेत इत्युक्ते नञ् घटितवाक्यं. निषेधः खलु, सर्वोऽपि अग्रे निषेधः. प्रारम्भस्तु व्रतं कर्तव्यपदार्थं वक्ष्यामि इति आरम्भः कृतः. यद्यत् न कर्तव्यं तदेव परिगणितं. तर्हि इदानीम् उपक्रमस्य अनुरोधो न भवति. तर्हि उपक्रमानुसारेण एतेषु वाक्येषु विधेयः कश्चन अर्थः अपेक्ष्यते. तर्हि किं करणीयं? नेक्षेत इत्यत्र नञः इदानीं प्रत्ययार्थेन सम्बन्धो नास्ति. नञः यदा प्रत्ययार्थेन सम्बन्धः तदा निषेधो भवति. नञः धातुना सह सम्बन्धः कल्प्यते चेत् पर्युदासो भवति. पश्यामः. इदानीम् अनीक्षणं कुर्यात्. नेक्षेत इत्यत्र ईक्षणं न कुर्यादिति न, अनीक्षणं कुर्यादित्यर्थः. अनीक्षणं कुर्यादित्युक्ते अनीक्षणं किं कथं कर्तव्यम्? उद्यन्तं तत्र सर्वकार्येषु सङ्कल्पः अविनाभूतो भवति इति कृत्वा सङ्कल्पः अत्र लक्ष्यते. उद्यन्तम् आदित्यं नेक्षिष्ये इति सङ्कल्पः कर्तव्यः अत्र विधीयते. तर्हि इदं विधिवाक्यं जातम्. अहं लौकिकम् उदाहरणं प्रदर्शयामि. अब्राह्मणमानय ब्राह्मणं न आनय
अनयोः वाक्ययोः अर्थभेदः अस्ति। अब्राह्मणमानय इति यदा उच्यते तत्रापि नञ् वर्तते, मया न ब्राह्मणमानय इति प्रयोक्तुं शक्यते, स एव अर्थः। परन्तु नञः तत् ब्राह्मणशब्दार्थेन सम्बन्धोऽस्ति इति बोधयितुं समासः कृतः मया। न ब्राह्मणमानय, अब्राह्मणमानय इति अर्थं यः स्वीकरोति सः अन्यं कञ्चन आनयति। परन्तु ब्राह्मणं न आनय इति यदा उच्यते तदानीं किमपि तेन कर्तव्यं न भवति, तूष्णीं स्थीयते चेदपि भवति। ब्राह्मणम् अस्य वाक्यस्य सः विषयो न भवति। ब्राह्मणं न आनय इत्येतावदेव कृतं, तर्हि कमपि आनयतु वा मा वा शास्त्रं चरितार्थम् अन्यदेकं कथयामि। अकलञ्जं भक्षयेत्, कलञ्जं न भक्षयेत्। कलञ्जं न भक्षयेत् इत्युक्ते अन्यद् भक्षणीयम् इति नार्थः, एतद् न भक्षणीयं तावदेव। परञ्च अकलञ्जं भक्षयेत् इति यदि कथयामि तदानीं किञ्चित् भक्षणीयम्, एवञ्च कलञ्जं न स्यात्, कलञ्जात् भिन्नं किञ्चित् भक्षणीयम्। एवञ्च पर्युदासः यदा भवति तदानीं विधिवाक्यं तत् सम्पद्यते, निषेधवाक्यस्थले तु किञ्चिन्न कर्तव्यं तावदेव अवगम्यते, ततः प्रवृत्तिः कापि न। परन्तु पर्युदासस्थले तु प्रवृत्तिर्भवति, प्रवृत्त्या भवितव्यं पर्युदासस्थले। एवञ्च शास्त्रीय दृष्ट्या एवं लक्षणम् उच्यते, पर्युदासस्य विज्ञेयः यत्र उत्तरपदेन नञ्, उत्तरपदेन इत्युक्ते भावनातः अतिरिक्तं सर्वमपि, धातुरपि उत्तरपदम् इत्येव उच्यते। यत्र कुत्र भावनातः अन्यत्र नञः सम्बन्धो भवति चेत् तदानीम् उत्तरपदं तत्र पर्युदासः। यदि भावनायां सम्बन्धः प्रतिषेधस्सविज्ञेयः क्रियया सह यत्र नञ्, क्रिया नाम भावना, मीमांसकमते तत्र सम्बन्धो भवति चेत् तत् प्रतिषेधवाक्यं भवति। एवं पर्युदासस्य निषेधस्य च भेदो वर्तते, पर्युदासः विधिर्भवति, निषेधस्तु अन्यः इति। अनन्तरं यावज्जीवं यावज्जीवं केचन निषेधाः परिपालनीयाः इत्युक्ते सन्ति, यावज्जीवं परिपालनीयाः निषेधाः, उपनयनात् प्रभृति यावज्जीवं परिपालनीयाः निषेधाः अनेके सन्ति। तर्हि तेषां मध्ये यदा अतिक्रमः भवति तदा दोष एव। यावत्पर्यन्तं शास्त्रेण अनुमतं वर्तते प्राग् उपनयनात् कामचार कामवाद कामभक्षाः, तत्र क्लेशो नास्ति दोषो नास्ति, उपनयनात् परं एते निषेधाः प्रवर्तन्ते तदा तस्य अतिलङ्घने दोषः भवत्येव, प्रायश्चित्तञ्च करणीयमेव। वर्तते अनुमतिर्दत्ता, कैश्चिदेवम् उच्यते अशीतिवर्षोत्तरं प्रायः शास्त्र अतिक्रमे दोषो नास्ति, तथा किमपि अस्ति वा? अस्ति, अत्र एकस्मिन् अधिकरणे इदं विचारितं वर्तते, प्रायेण लशुनादयः पदार्थाः अपि निषिद्धाः सन्ति, परन्तु ते पदार्थाः यदि आरोग्यार्थम् औषधरूपेण स्वीक्रियन्ते चेत् तदानीं दोषो नास्ति। परन्तु मद्यं नित्यं ब्राह्मणः इति वर्तते, औषधरूपेण स्वीकरोमि इत्यपि तस्य नास्ति, सर्वथा तारतम्यं विद्यते। एवं रीत्या केचन सन्दर्भ अनृतं नवदेत् इति वर्तते, अनृतवदनं निषिद्धं, परन्तु केषुचित् सन्दर्भेषु अनृतवदनमेव धर्मः भवति। तत्र यदि तेन अन्यस्य उपकारो भवति, अन्यस्य रक्षणं भवति चेत् तदानीम् अनृतं कर्तव्यं भवति। इदानीं गवाद्यर्थं गवादिरक्षणार्थम् अनृतमपि वक्तव्यं, तदानीं दोषो नास्ति। अभ्यनुज्ञाविधिः इति उच्यते, निषेधवाक्येन यद् निषिद्धं यस्मिन् कृते पापं भवति इति उच्यते, ततः परम् अभ्यनुज्ञाविधिः, एतादृशपरिस्थितौ तत् क्रियतां क्लेशो नास्ति इति उच्यते चेत् तदानीं कर्तुं शक्यते। अभ्यनुज्ञाविधिर्नास्ति चेत् तदानीं निषेधः सर्वथा परिवर्तनीयः। केचन अग्निशोम्यादिहिंसामपि अभ्यनुज्ञात्वेन इच्छन्ति, वयं तु तावत् तथा मीमांसकैः तथा नाङ्गीक्रियते एव, साङ्ख्यादिवित् अस्माभिः न उच्यते। अन्यः एकः अंशः अस्ति खलु, सिद्धे व्युत्पत्तिविषये सिद्धे व्युत्पत्तिविषये वक्तव्यमस्ति। अत्र प्राभाकरमतं भाट्टमतम् इति मीमांसायां प्रस्थानद्वयं, तत्र भाट्टमते सिद्धे व्युत्पत्तिरस्ति, भाट्टमते
यथा नैयायिकाः कथयन्ति तयैव प्रक्रियया अत्र सिद्धेऽपि व्युत्पत्तिरस्ति अद्वैतिनामपि इष्टं परन्तु कस्मिन् अंशे अनिष्टम् इत्युक्ते वेदवाक्यं तु विधिवाक्यमेव सार्थकम् इति मीमांसकानां पक्षः वेदान्तवाक्यस्य पृथक् सार्थक्यं नास्ति विधिशेषत्वं साक्षात् भट्टपादैरुक्तम् एतेन क्रत्वर्थ आत्मप्रतिपादनेन उपनिषदां नैराकाङ्क्ष्यं व्याख्यातम् उपनिषदि यत् आत्मतत्त्वं बोधितं तत्सर्वं क्रतुशेषः क्रत्वङ्गम् इति भट्टपादैः अर्थवादाधिकरणे निरूपितमस्ति कृतम् उपनिषद् सत्यं तत्र तत्र त्रिविधम् आत्मज्ञानं व्याकरणाधिकरणे भट्टपादैर्निरूपितम् एकं शरीर इन्द्रियादिव्यतिरिक्ततया आत्मप्रतिपादनम् उपनिषत्सु वर्तते तदेकम् आत्मज्ञानं तस्य आत्मज्ञानस्य फलं तु विधिशेषत्वमेव विवेकः विवेकः एवं ज्ञात्वा एव कर्तुं शक्यते अपरम् आत्मज्ञानं भवति उपासनार्थम् उक्तम् आत्मज्ञानं तत्र उपासनार्थं यद् आत्मज्ञानम् उक्तं तत्र तु उपासनाविधिरेव वर्तते इति कृत्वा तत्र क्लेशो नास्ति उपासनाविधिः स्वीक्रियते स्वीक्रियते वा इत्येव प्रश्नः अस्माकं कर्तृत्वेन इत्युच्यते अत्रापि कश्चन कर्तुं भवेत् अदेव मया उक्तं यत्र त्रिविधम् आत्मज्ञानम् एकम् आत्मज्ञानं देहादिव्यतिरिक्ततया आत्मानं बोधयति तज्ज्ञानं क्रत्वर्थमेव क्रतुशेषः परन्तु उपासनात्मकज्ञानार्थं किञ्चित् आत्मज्ञानं वर्तते परमात्मज्ञानं तत् जीवात्मज्ञानं तथा नास्ति तादृशपरमात्मज्ञानं यद्वर्तते तत् तत्रैव उपासनाविध्यर्थं वर्तते इति कृत्वा तत एव विधिः अङ्गीक्रियते अपूर्वं भवति फलं भवति एवं तृतीयं मोक्षजनकम् एकम् आत्मज्ञानमपि अस्ति परमात्मज्ञानं तस्य तु विधिप्रवेशः नास्ति विध्यर्थत्वं नास्ति परन्तु ततः प्राक् उपासनाया वर्तते उपासनायां विधिं स्वीकृत्य सर्वोप्यंशः तत्र सङ्घटनीयः इति पक्ष उपासना आत्मज्ञानविषये पक्षत्रयं तत्र निरूपितं वर्तते तृतीयः पन्थाः अपि नाङ्गीक्रियते यतः उपासनया मोक्षः इति न अविरोधे सत्य अविरोधे भट्टनयः धन्यवादः समर्पयामि बहु अस्माभिः ज्ञातं लब्धं च अग्रेपि काले कदाचित् भवतां यदि सहायम् अपेक्षेत अवश्यम् एवमेव अनुगृह्णन्तु भवन्तः इति सम्प्रार्थ्य करोमि।